अर्जुन उवाच जयसि चेत् कर्मणास्ते मतबुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चितं येन श्रेयम् आप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्माणं मनरन्वान् नैष्कर्मं पुरुषोऽश्नुते न च सन्नशनादेवा सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठति अकर्मकृत् कार्यते हि अवश्यकर्म सर्वप्रकृतिर्जैर्गुणैः कर्मेन्द्रियाणि संयम्य या अस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा तचाराश उच्यते यस्तु कर्मयोगम् असक्तो स विशिष्यते नियतं कुरु कर्म तं कर्म जो हि अकर्मणा शरीरजत्रा विजाते न प्रसिद्धेत् अकर्मणा यज्ञार्थात् कर्मणोऽन्यत्र लोकायं कर्मबन्धनं तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर सहजज्ञा प्रजा सृष्टा पुरा वाचा प्रजापति अनेन प्रजाभिषद्धं मेषामस्तु इष्टकामधु देवान् भवैतानेन ते देवान् भवयन्तु वा परस्परं भवयन्तः श्रेयः परम् अवाप्स्यत इष्टान् भोगान् हि वो देवान् दर्शन्ते यज्ञभाविता तैर्दत्तान् प्रदयेभ्यो यो भुङ्क्ते तेन एव स यशिष्टाशिनः सन्तमुच्यन्ते सर्वकिल्बिषा भुञ्जाते तु अहं पापा ये पचन्ति आत्मकारणात् अन्नात् भवन्ति भूतानि पर्यन्नात् अन्नभाव सुमेश 3.14 थर्ड चैप्टर 14 अन्नात् थर्ड चैप्टर 14 अन्नात् भवन्ति भूतानि पर्यन्नात् अन्नसम्भव यज्ञात् भवति स्वर्जन्न यज्ञ कर्म समुद्भव कर्म ब्रह्मोद्भवं विद्धि ब्रह्मक्षारं समुद्भवं तस्मात् सर्वगतो ब्रह्म नित्यं यज्ञ प्रतिष्ठितम् एवं प्रवर्तितं चक्रं ननु वर्तयति यया अघैरिन्द्रियारामो मोघं पार्थ स जीवति अस्तु आत्मरतिरेव सदात्मतृप्तश्च मानव आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न च सर्वभूतेषु कश्चिदर्थं व्यपाश्रयः सततं कार्यं कर्म समाचर अशक्तो हि आचरन् कर्म परम् आप्नोति पुरुषः कर्मणैव हि संसिद्धिम् अस्तितो जनकादय लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हति यद्यद् आचरति श्रेष्ठस्तत्तद् एवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते तस्ति कर्तव्यं त्रिषु लोकेषु किञ्चन ननावप्तमवप्तव्यं वर्त एव च कर्मणि यदि ह्यं न वर्तेयं जातो कर्माणि अतन्द्रिता मम वर्तान वर्तन्ते मनुष्य पार्थ सर्वशः उत्सितयोरिमे लोका न कुर्यं कर्म चेदहं शङ्करस्य च कर्ता स्यामुपहन्नम् इमा प्रजा शक्ता कर्माणि अविद्यक्ष यथा कुर्वन्ति भारत कुर्याद्विद्यं तथा शक्तश्चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनायेदज्ञानो कर्मसङ्गिनं जोषयेत् सर्वकर्माणि विद्वान् युक्तो समाचरन् प्रकृते क्रियमाणानि गुणकर्माणि सर्वशः अहङ्कारम् इति मन्यते तत्त्वविद्यु महाबाहो गुणकर्म विभागयो गुणगुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढः सज्जन्ते गुणकर्मसु तन्ना कृष्णविदमेतान् कृष्ण भिन्ना विचालयेत् मयि सर्वाणि कर्माणि सन्नश्चात्मचेतसा निराशीर्निर्ममो भूत्वा युद्धस्य विगतो जरा एमे मतम् इदं नित्यम् अनुतिष्ठन्ति मानवतः
शुद्धेऽपि कर्मभिः ये तु एतादेभ्यः यन्तो ननुतिष्ठन्ति मे मतम् सर्वज्ञानो विगुणस्तं विद्धि नष्टन् अचेतसन् सादृशं चेष्टते स प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यसि चर्थे रागदेशौ व्यवस्थितौ तौर्यश्च गच्छेत् तौर्यश्च परिपन्थिनम् श्रेयो सधर्म विगुणात् परधर्म सनुष्ठितं सधर्म विगुणं श्रेयो परधर्म भयावत् अर्जुन उवाच अथो केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छमपि श्रेया बलोदीव नियोजितः श्रीभगवानुवाच कामेश क्रोधेश रजगुणो समुद्भवः महाशनो महापाप्मा विद्धेनं मे वैरिणम् धूमेनाव्रियते वाणी यथा आदर्शमलेन च यथा उल्बेनावृतो गर्भास्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनानुत्तपैरिणा कामरूपेण कौन्तेय दुष्पुरेण अनालेन च इन्द्रियाणि मनोबुद्धिरस्य अधिष्ठानमुच्यते एतैर्विमोहयति एषा ज्ञानम् आवृत्तदेहिनम् तस्मात् यस्य महाबाहो निगृहीतानि सर्वशः पचपुरयेनं ज्ञाननाशनम् इन्द्रियाणि पराणि आहुरिन्द्रियेभ्यो परं मनः मनुष्यस्तु परा बुद्धिर्यो बुद्धे परतस्तशु बुद्धे परं बुद्ध्वा संस्थापात्मानमात्मना जयि शत्रुं महाबाहो कामरूपं दुराशदम् हरे कृष्ण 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 हरे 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 राम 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 हरे हरे हरि हरि one more time. Om Agnanatimirandasya Gyananjana Shalakaya